सर्वेभ्यो नमो नमः। भवतां समेषां ईपीजी पाठशाला परियोजनायां सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः राष्ट्रीय संस्कृत संस्थानस्य वेदव्यास परिसरे व्याकरण विभागे अध्यापकः अस्मि। अधुना पाठेऽस्मिन् स्वादिसन्धि प्रकरणात् भो भगो घो अपूर्वस्य योषी इति सूत्रमधिकृत्य तथा ससजुषोरुः इति सूत्रञ्च अधिकृत्य प्रतिपादयामि। भो भगो अघो अपूर्वस्य योषी इति हि सूत्रम्। रोः सुपि इत्यतः रोः इति पदं षष्ट्यन्तम् अनुवर्तते। यः इति प्रथमान्तं पदं सूत्रे निर्दिष्टम्। ऋत्वस्य यत्वं विधीयते अनेन सूत्रेण। भोच भगोच अघोच अपूर्वश्च एतेषां समाहारः भो भगो अघो अपूर्वम्। तस्य भो भगो अघो अपूर्वस्य। भो भगो अघो अपूर्वस्य इत्येतत् रोः इत्यस्य विशेषणम्। अः पूर्वः यस्मात् सः अपूर्वः अवर्णपूर्वः इत्यर्थः। एवञ्च भो भगो अघो पूर्वकस्य अवर्णपूर्वकस्य च रोः यत्वं स्याद् अशि परे इति अस्य सूत्रस्य अर्थः लभ्यते। वाक्यान्वाख्याने अस्य सूत्रस्य प्रवृत्तिर्भवति। देव जस् इह इति हि लक्ष्यम्। अस्मिन् लक्ष्ये देव जस् इह इति स्थिते अनुबन्धलोपे कृते देव अस् इह इति जाते अकः प्रथमा द्वितीययोरचिपरे पूर्वसवर्णदीर्घः एकादेशः स्याद् इत्यर्थकेन प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्णदीर्घे कृते देवास् इह इति जाते पदान्तस्य सस्य शजुशब्दस्य च रुः स्यात् इत्यर्थकेन सशजुषोरुः इति सूत्रेण ऋत्वे देवारिह इति जाते अनुबन्धलोपे देवारिह इति जाते एतत्पूर्वस्य रोः यादेशः स्याद् इत्यर्थकेन अनेन भो भगो घो पूर्वस्य योषी इति सूत्रेण रोः यादेशे कृते देवाई इह इति जाते ततः परम् अवर्णपूर्वयोः पदान्तयोः यवयोः लोपो वा स्यादशि इत्यर्थकेन लोपशाकल्यस्य इति सूत्रेण विकल्पेन यलोपे च कृते देवा इह इति रूपं सम्पद्यते। लोपस्य वैकल्पिकत्वात् लोपाभावपक्षे देवाई इह इति रूपं च भवति। अत्र देवा इह इति जाते आद्गुणः इति सूत्रेण गुणादेशस्तु न अवर्णादच्परकत्वात् गुणः प्राप्तः परन्तु गुणादेशो न भवति। पूर्वत्रासिद्धम् इति सूत्रानुसारम् आद्गुणः इति सूत्रदृष्ट्या लोपशाकल्यस्य इत्यस्य सिद्धत्वात् यकारेण व्यवधानात् अच्परकत्वाभावात् अत्र गुणः न भवति। एवं च अस्य सूत्रस्य अर्थः उदाहरणं च दृष्टम्। अधुना अत्र कश्चन विचारः क्रियते। सूत्रे सन्धिः कुतो न इति कश्चन विचारः। अत्र सूत्रे सन्ध्यभावः साधुः एव इति प्रतिपाद्यते। अत्र सूत्रे भो भगो अघो पूर्वस्य योषी इत्यस्मिन् सूत्रे भगो अघो इति अघो अपूर्वस्य इति च वर्तते। उभयत्र पदान्तात् एङः अतिपरे पूर्वरूपम् एकादेशः स्यादित्यर्थकेन एङः पदान्ताद् अति इति सूत्रेण पूर्वरूपेण भाव्यमासीत्। तत्र वर्तते पदान्ताद् एङः अवर्णपरकत्वं ह्रस्वकारपरकत्वम्। अतः एङः पदान्ताद् अति इति सूत्रेण पूर्वरूपं कुतो न इति प्रश्नः। नेक्स्ट प्रश्नस्य अस्य समाधानद्वयं वर्तते। तत्र प्रथमं समाधानम् आदौ पश्यामः। अत्र सन्ध्यभावः सौत्रत्वात् साधुः इति मन्तव्यः इति प्रथमं समाधानम्। छन्दोवत् सूत्राणि भवन्ति इत्युक्तत्वात् एतेषां सूत्राणां ऋषिप्रणीतत्वात् एतेषां सूत्राणां छन्दोतुल्यत्वम् अस्ति। यथा छन्दसि अर्थात् वेदे लोके दृष्टाः यादृशाः प्रयोगाः तेभ्यः प्रयोगेभ्यः विपरीताः भिन्नाः एव प्रयोगाः भवन्ति। अतः एतेषां सूत्राणां च वेदतुल्यत्वात् लौकिक प्रयोगे यथा शास्त्र प्रवृत्तिः तथा
शास्त्रस्य प्रवृत्तिः एतेषु सूत्रेषु न भवति। तदनुसारेण भगो अघो तथा अघो अपूर्वस्य इत्यत्र एङ् पदान्तादति इति शास्त्रस्य प्रवृत्तिः न भवति। अतः अत्र पूर्वरूपाभावः सौत्रत्वात् साधुः इति बोध्यः। अथ द्वितीयं समाधानम्। अत्र द्वितीयं समाधानं भवति अत्र सन्ध्यभावः न्याय्य एव। कथमयं सन्ध्यभावः न्याय्यः अत्र इति चेत् उच्यते भोस् भगोस् अघोस् इति सकारान्ताः निपाताः एते एतेषां सकारान्तानाम् अथवा एतेषामेव सकारान्तानां कृतरुत्वानां भोर्भगोर् अघोर् इति एतेषां रान्तानाम् अनुकरणम् अत्र सूत्रे कृतम् इति मन्तव्यम्। अर्थात् सूत्रे सकारान्तानां भोस् भगोस् अघोस् इत्येतेषां शब्दानाम् अनुकरणं कृतम् इति वा अथवा सकारान्तानाम् एतेषां कृतरुत्वानां रान्तानाम् अनुकरणं वा अत्र सूत्रे कृतमिति बोध्यम्। तेन अनेन सूत्रेणैव भो भगो पूर्वस्य इति सूत्रेणैव अत्र यत्वे कृते लोपशाकल्यस्य इति सूत्रेण यलोपे भो भगो अघो इति रूपं निष्पद्यते। एवं निष्पन्ने सति एङ् पदान्तादति इति शास्त्रदृष्ट्या यलोपविधायक शास्त्रस्य लोपशाकल्यस्य इत्यस्य असिद्धत्वात् अत्र सर्वत्र यकारेण व्यवधानात् पदान्ताद् एङः अत्परकत्वाभावात् पूर्वरूपं नैव भवति। अतः अत्र पूर्वरूपाभावः न्याय्य एव। अनयोर्द्वयोर् समाधानयोर्मध्ये द्वितीयं समाधानमेव अत्यन्तं युक्तम्। अयमेव पक्षः युक्तः। अन्यथा भगो अघो अपूर्वस्य रोहो यादेशः इत्युक्ते यदि ते ओकारान्ता निपाता इति स्वीकृते सति अथवा भो पूर्वकस्य रोहो यादेश इत्येतावद् मात्रम् अर्थे स्वीकृते प्रभोरिदम् इत्यत्र तथा सुप्रभा गौः यस्य सुप्रभगुः तस्य सुप्रभगोरिदम् इत्यत्र तथा रघोरिदम् इत्यत्रापि यत्वं स्यात्। अत्र च रुः भो भगो अघो पूर्वकश्च वर्तते। अतः भवति चायं भो शब्दादि पूर्वः रुः इति कारणात् अत्रापि ऋत्वस्य स्थाने यत्वं स्यात्। अतः द्वितीयं समाधानमेदुक्तं भोस् भगोस् इति सकारान्त निपातानाम् अनुकरणमिति वा उत तेषामेव कृतऋत्वानाम् अनुकरणं वा इति पक्ष एव स्वीकर्तव्यः। तेन अत्र सन्ध्यभावश्च न्याय्य एव इत्यायाति। अत्र आशंका किमर्थं सकारान्त निपातानाम् अनुकरणमिति मन्तव्यम्। यत्र अतिव्याप्तिः वर्तते सकारान्त निपाता भावे तेषां स्वीकाराभावे प्रभोरिदं सुप्रभगोरिदं रघोरिदम् इत्यादौ इत्यत्र अतिव्याप्तिः प्रदर्शिता। तत्र च अतिव्याप्तिः लक्षणप्रतिपदोक्तपरिभाषया वारयितुं शक्यते। प्रभोरिदं सुप्रभगोरिदं रघोरिदम् इत्यादौ यः भो शब्दः भगो शब्दः अघो शब्दश्च वर्तते सः लाक्षणिकः। सूत्रे प्रतिपदोक्तानामेव ग्रहणात् लक्षणप्रतिपदोक्तपरिभाषया प्रभोरिदं सुप्रभगोरिदं रघोरिदम् इत्यादौ लाक्षणिकत्वात् तेषां ग्रहणं न भवति सूत्रस्थ भवो भगो अघो इति शब्देन। अतः तत्र ऋत्वं वारयितुं शक्यते खलु इति चेत् तस्य समाधानम् उच्यते। एवं सति विभाषा भवद्भगवत् अगवता मोच्छावस्य इति वार्तिकं वर्तते। अनेन वार्तिकेन भवच्छब्दात् भगवच्छब्दात् अगवच्छब्दात् च सुप्रत्यये परे सम्बुध्येकवचने परे अत्र अव इत्यस्य ओकारादेशः विधीयते तकारस्य च ऋत्वं विधीयते भवच्छब्दे अव इत्यस्य ओकारादेशे भो इति जातं तकारस्य ऋत्वं भोर्स् इति तदपरं सुलोपे कृते भोर् इति रूपम्। एतेषामपि लाक्षणिकत्वात् सूत्रोपात् भो भगो अघो इति शब्देन एतेषां लाक्षणिकानां वार्तिकनिष्पन्नानां ग्रहणं न स्यात्। एतेषामपि लाक्षणिकत्वात् इष्यते तु वार्तिकनिष्पन्नानामपि रुभीष्टानाम् एतत् सूत्रोपात्त भो भगो अघो शब्देन ग्रहणम्। अतः लक्षणप्रतिपदोक्तसञ्चारे वार्तिकनिष्पन्नानां संग्रहो न स्यात्। अथ नापि अर्थवद्ग्रहणपरिभाषया प्रभोरिदम् इत्यादौ यत्वं वारयितुं शक्यते। तत्र विद्यमानानां भोर् भगोर् अघोर् इत्यादि शब्दानां प्रभोरिदं सुप्रभगोरिदं रघोरिदम् इत्यादौ वर्तमानानां भोर्
भगोर अघोर इत्यादि शब्दानाम् अनर्थकत्वात् अर्थवद्ग्रहण परिभाषया च तत्र ऋत्वं वारयितुं शक्यते खलु इति चेत् न। वार्तिक निष्पन्नानां रुविशिष्टानामेव अर्थवत्वं भवति। वार्तिक निष्पन्नाः ये भोर भगोर अघोर इत्यादि शब्दाः तेषां शब्दानां रुविशिष्टानामेव अर्थवत्वं, तत्र भो भगो अघो इत्यादीनाम् अर्थवत्वं नास्ति। अतः अर्थवद्ग्रहण परिभाषयापि सूत्रोपात्त भो भगो अघो शब्देन वार्तिक निष्पन्नानां ग्रहणं न स्यात्। अतः नापि लक्षण प्रतिपदोक्त परिभाषया नापि अर्थवद्ग्रहण परिभाषया अत्र अतिव्याप्तिः परिहर्तुं शक्यते। तर्हि सकारान्त निपातमास्थाय तत् स्वीकृत्य तेषामेव रोः ऋत्वस्य यत्वविधानात् प्रभगोरिदं रघोरिदम् इत्यादौ तेषां सान्तनिपातत्वाभावात् सकारान्तस्य वा कृतऋत्वानाम् अनुकरणाभावात् अत्र अतिव्याप्तिः वारयितुं शक्यते। अतः द्वितीयं यत् समाधानमुक्तं तदेव युक्तम् इत्यायाति। ततः परम् अत्रैव सूत्रे अश्ग्रहणं किमर्थम्, अश्ग्रहणस्य किं प्रयोजनमिति विचारः क्रियते। आदौ अश्ग्रहण वैयर्थ्यमाशङ्क्य तस्य आवश्यकता च उच्यते। तत्र मागे शब्दरत्नकार दीक्षितयोर् मतभेदः वर्तते, तच्च अत्र अग्रे निरूप्यते। भो भगो गो पुरुषयोषि इत्यस्मिन् सूत्रे अशीति पदं किमर्थमिति प्रश्नः। अश्पदाभावे अशिपरे अश्भिन्ने च परे रोहो यत्वं स्यात् इत्यर्थः सिद्ध्यति। अश्भिन्ने रोहो यत्ववारणाय अशीत्यावश्यकमेव इति चेत् न। आलोचयामश्चेत् अश्भिन्नः प्रत्याहारः खर्। एवं सति खरिपरे रोहो रेपस्य विसर्ग विधानार्थं सूत्रं सिद्धमस्ति खरवसानयोर् विसर्जनीयः इति। एवं च देवाः सन्ति इत्यत्र इत्यस्मिन् लक्ष्ये ऋत्वोत्तरं देवार् सन्ति इति जाते भो भगो अगो पुरुषयोषि इत्यस्मिन् सूत्रे अश्ग्रहणाभावे अत्र यत्वे नेक्स्ट यलोपे च कृते देवाः सन्ति इत्यनिष्टं स्यात्, अतः अत्र अनिष्टवारणार्थम् अश्पदम् आवश्यकम्। अतः देवाः सन्ति इत्यभीष्टं रूपं न सिद्ध्येत् इति चेत् न। अत्र खर्परकत्वात् खरवसानयोर् विसर्जनीयः इति सूत्रेण विसर्गः अवश्यं भवति। तथा सति देवाः सन्ति इत्यभीष्टं रूपं सिद्ध्यत्येव। एवं च अश्भिन्ने खरि यत्ववारणाय अश्ग्रहणम् अनावश्यकम्। तस्मिन् खरिपरे विसर्गस्य अवश्यं प्रवृत्तेः। एवं च खरिपरे विसर्गस्य प्रवृत्त्या ऋत्वस्य विधीयमानं यत्वं परिशेषन्यायात् अशि एव प्रवर्तते इति ज्ञातुं शक्यते। अतः अशीत्यनुक्तावपि अशिपरे यत्वं भवति इति विषयस्य सुगमत्वात् अश्ग्रहणं मास्तु इत्याक्षेपस्य आशयः। अस्य समाधानमुच्यते। अश्पदाभावे देवार् सन्ति इत्यत्र खरिपरे विसर्गे कृते देवाः सन्ति इति जाते अत्र विसर्गे स्थानिवदादेशो णल् विधौ इति सूत्रेण ऋत्वम् अतिदिश्य ऋत्वातिदेशात् विसर्गस्य स्थाने सूत्रेण अनेन यत्वं स्यात् इति। स्थानिवद्भावेन अत्र यत्वबाधनार्थं सूत्रे अस्मिन् अश्ग्रहणम् आवश्यकम् इति भट्टोजिदीक्षितेन समाहितम्। तत्र आशंका कृता अत्र यत्वस्य रेफस्य स्थाने प्रवर्तमानत्वात् अल्विदित्वात् अल्विधौ स्थानिवद्भाव निषेधात् विसर्गे ऋत्वस्य अतिदेशो न भवति। अतः स्थानिवद्भावेनापि विसर्गस्य स्थाने यत्व प्राप्तिः नास्ति। अतः करिपरे यत्वं नैव प्रवर्तते स्थानिवद्भावेनापि। अतः तत्र यत्ववारणाय च अश्पदम् अनावश्यकमेव इति आक्षेपे कृते तस्य समाधानमुक्तं दीक्षितेन। न ह्ययम् अल्विधिः भो भगो वो पुरुषयोषि इत्यत्र रोहो सुपि इत्यतः रोहो इत्यस्य अनुवर्तनात् ऋत्वस्यैव अत्र स्थानित्वेन आश्रयणात् ऋत्वस्य रु इति समुदाय वृत्तिधर्मत्वात् अल्वृत्तिधर्मत्वाभावात् तदाश्रित्य प्रवर्तमानस्य कार्यस्य यत्वस्य अलाश्रय विधित्वं नास्त्येव। अतः तस्मिन् यत्वे कर्तव्ये स्थानिवद्भाव प्रवृत्तेः वारयितुं सुतराम् अशक्यत्वात्। अतः स्थानिवद्भाव प्रवृत्त्या अश्पदाभावे खरिपरेपि विसर्गस्य स्थानिवद्भावेन ऋत्वमतिदिश्य यत्वं स्यादेव तद्वारणाय अश्ग्रहणम् आवश्यकमेव इति दीक्षितेन समाहितम्। कृते तु अश्ग्रहणे अश्परत्र नास्ति इति कारणात् स्थानिवद्भावेनापि ऋत्वातिदेशे अश्परकत्वाभावात् तत्र यत्वं वार्यते इति तस्य अभिप्रायः।
इत ऊर्ध्वं शब्दरत्नकारस्य मतस्य विवरणं दीयते अत्र। शब्दरत्नकृत्तु भो भगो घो अपूर्वस्य योषि इत्यस्मिन् सूत्रे अश्ग्रहणम् आवश्यकमेव इत्यभिप्रैति, परन्तु दीक्षितेन यत् प्रयोजनमुक्तं देवाः सन्ति इत्यत्र यत्त्ववारणमिति तस्मिन् विषये विप्रतिपद्यते शब्दरत्नकारः, तदत्र निरूप्यते। देवाः सन्ति इत्यत्र विसर्गः आदेशः, स च विसर्गः खरवसानयोर्विसर्जनीयः इति सूत्रेण प्रवृत्तः। तस्मिन् सूत्रे तत्र च विसर्गस्य स्थानित्वेन रेपः निर्दिष्टः। रोरि इत्यतः रः इति तत्र अनुवर्तते, अतः तत्र रेपः स्थानित्वेन निर्दिष्टो वर्तते। अतः विसर्गादेशः अल् स्थानिकः। अतः यत्त्वं विसर्गस्य स्थानित्वेन निर्दिष्टं रेफम् अलम् आश्रित्य प्रवर्तते, अतः अयम् अल् विधिरेव। अतः अत्र विसर्गस्य स्थानिवद्भावेन रुत्वम् अतिदेष्टुं न शक्यते, अतः अत्र यत्त्वस्य प्राप्तिरेव न इति। तर्हि एवं सति कुत्र यत्त्ववारणार्थम् अश्ग्रहणं कर्तव्यम् इति प्रश्नः मनसि उदेति। तस्य समाधानमुच्यते। पयःसु इत्यत्र पयस्सु इत्यत्र यत्त्ववारणाय अश्ग्रहणम् आवश्यकमिति। पयःशब्दात् सप्तमी बहुवचने सुप्रत्यये अनुबन्धलोपे पयस्सु इति जाते ससजुषोरुः इति सूत्रेण ऋत्वे पयरुसु इति जाते अनुबन्धलोपे पयर्सु इति जाते तत्र रोः सुपि इति सूत्रेण रोः विसर्गः, तेन सूत्रेण विसर्गे कृते पयःसु इति रूपं पयस्सु इति रूपं सम्पन्नं भवति। खरवसानयोर्विसर्जनीयः इति सूत्रेणैव पयर्सु इत्यवस्थायां रेपस्य विसर्गे सिद्धे पुनः रोसुपि इति इदं सूत्रं किमर्थं? तर्हि उच्यते सिद्धे सत्यारभ्यमानो विधिः नियमाय भवति इति। तर्हि सुपि परे सप्तमी बहुवचने परे विसर्गश्चेत् तर्हि रोरेव इति। ऋत्वभिन्नस्य रेपस्य विसर्गो न इति तात्पर्यम्। तेन गीर्षु इत्यादौ न विसर्गः, तत्र यः रेपः वर्तते सः ऋत्वावयवः रेपो न, अतः तत्र रेपस्य विसर्गो नास्ति। अतः सप्तमी बहुवचने परे विसर्गः कर्तव्यश्चेत् रेपस्य स च रेपः ऋत्वस्य अवयवो भवेत् इति। ऋत्वस्य स्थाने एव विसर्गः कर्तव्यः इति। एवं च अत्र पयःसु इति जाते अत्र विसर्गविधायक शास्त्रे रोसुपि इत्यस्मिन् शास्त्रे विसर्गस्य स्थानित्वेन रोः उपादानात् तत्र विसर्गस्य ऋत्वस्थानिकत्वात् समुदायस्य स्थानित्वेन उपादानात् अत्र यत्त्वे कर्तव्ये विसर्गे स्थानिवद्भावेन ऋत्वस्य अतिदेशो भवति। एवं सति अत्र यत्त्वं स्यात्, अत्र अनिष्टं च स्यात्। अतः अत्र स्थानिवद्भावेन यत्त्ववारणाय विसर्गस्य स्थानिवद्भावेन ऋत्वातिदेशेन यत्त्वस्य प्राप्तिः तद्यत्त्ववारणाय अश्ग्रहणम् आवश्यकम् इति शब्दरत्नकृत् अभिप्रैति। यदि रोसुपि इत्यस्मिन् सूत्रे च रोरीत्यतः रः इत्यनुवर्तते, अतः रोः रेपस्य विसर्गः इति उच्यते, तदा तु स्थानिवद्भाव अप्रसक्त्या, यतोहि पुनः तत्र विसर्गस्य स्थानित्वेन रेपस्यैव अलवर्णस्यैव निर्दिष्टत्वात् पुनः अत्र यत्त्वस्य अलाश्रय विधित्वात् स्थानिवद्भावस्य प्रसक्तिर्न, अतः अश्ग्रहणम् अनावश्यकमेव, परन्तु लोपशाकल्यस्य इत्यत्र अनुवृत्त्यर्थं तदावश्यकम् इति मन्तव्यम्। एवं च अश्ग्रहणं लोपशाकल्यस्य इत्यत्र अनुवृत्तये, यदि रोसुपि इत्यत्रापि रः इत्यस्य अनुवृत्तिरस्ति चेत् रोरि इत्यस्मात् सूत्रात्। एवं च अयं भेदः वर्तते दीक्षित शब्दरत्नकृतोः। तर्हि स्थानिवत् सूत्रे दृष्ट्या कः अर्थः, दीक्षितस्य अभिप्रायः कः, शब्दरत्नकारस्य अभिप्रायः कः इति अत्र कः भेदः स्थानिवत् सूत्रविषये इति अल्पैः शब्दैः प्रतिपादयामि। दीक्षितः किं मनुते, करिष्यमानं कार्यम् अलाश्रयकं चेत्, अर्थात् करिष्यमान कार्य विधायक शास्त्रे यत् कार्यं कर्तुं स्थानिवद्भावः करिष्यमान कार्य विधायक शास्त्रे स्थानित्वेन उपात्तः अल् चेत् स्थानिवद्भाव निषेधः इति मनुते दीक्षितः। अतः अत्र यत्त्वविधायक शास्त्रे रोः स्थानित्वेन उपादानात् तस्य अल् भिन्नत्वात् तस्मिन् कर्तव्ये अत्र स्थानिवद्भावो भवति, अतः अत्र स्थानिवद्भावो भवति, अतः यत्त्वं प्राप्नोति इत्यत्र इत्ययम् अर्थः प्रतिपादितः दीक्षितेन। शब्दरत्नकृत्तु यस्मिन् आदेशे स्थानिवद्भावः चिकीर्षितः यत्किंचित् कार्यं कर्तुं
तदादेश विधायक शास्त्रे तदादेशस्य स्थानिवत्वेन अल् उपात्तश्चेत् स्थानिवद्भाव निषेधः इत्यभिप्रैति युक्तञ्च एतदेव। अतएव अग्रहीत इत्यत्र इटः दीर्घोत्तरं ग्रहधातोः लुङि प्रथम पुरुष एकवचन विवक्षायां तिपि अडागमे अग्रह ति इति जाते चलिप् प्रत्यये चले स्थाने सिचि इकारस्य इतश्च इति सूत्रेण इकारस्य लोपे अस्तिशजो प्रत्यय इति सूत्रेण तकारस्य ईडागमे सिचः अर्धात्कस्य द्वलादे सूत्रेण इडागमे तत्र इडागमस्य दीर्घ क्रियते ग्रहोलिटि दीर्घः इति सूत्रेण तेन सूत्रेण दीर्घे कृते अग्रह ईस् ईत् इति जाते झलोझलि इति सूत्रेण सकारस्य लोपः क्रियते तदपरं सवर्ण दीर्घे अग्रहीत इति रूपं संपद्यते। तत्र अग्रहीत इत्यत्र इटः दीर्घोत्तरं ग्रहोलिटि दीर्घः इति सूत्रेण दीर्घोत्तरम् अग्रह ईस् ईत् इति स्थिते दीर्घविधायक शास्त्रे ग्रहोलिटि दीर्घः इत्यस्मिन् शास्त्रे इट एव स्थानित्वेन उपादानं वर्तते। आर्धधात्कस्य इड्बलादेः इत्यस्मात् सूत्रात् इट् इति पदम् अनुवर्तते तच्च षष्ट्यन्ततया परिणमते च एवं च इट एव स्थानित्वेन उपादानात् दीर्घे ईकारे इट्त्वम् अतिदिश्यते स्थानिवद्भावेन ततः परम् इट ईटि इति सूत्रेण यस्य लोपः कृतः। अन्यथा दीर्घोत्तरम् इटः परत्र सकारस्य अभावात् अत्र लोपो न स्यात् परन्तु दीर्घे ईकारे इट्त्वम् अतिदेष्टव्यम्। एवं च दीर्घादेश विधायके तस्मिन् ग्रहोलिटि दीर्घः इत्यस्मिन् शास्त्रे इट् इत्ययं शब्द एव स्थानित्वेन उपात्तः इट्त्वं च इट् समुदाय वृत्तिधर्मः न तु अल् वृत्तिधर्मः अतः इट्त्वं दीर्घे ईकारे अतिदिश्यते अतः इटः परत्र सकारस्य सत्वात् लोपः कृतः तत्र सकारस्य। एवं च शब्दरत्नकारस्य यः अभिप्रायः यस्मिन् आदेशे स्थानिवद्भावः चिकीर्षितः यत्किंचित् कार्यं वा कर्तुं तदादेश विधायकं यत् शास्त्रं तत्र तस्य आदेशस्य स्थानित्वेन अल् उपात्तश्चेत् तर्हि तत्र स्थानिवद्भाव निषेधो भवति इत्यभि अयमेव पक्षः युक्तः तेनैव अग्रहीत इति रूपं च सम्पन्नम्। अतः तर्हि अग्रहणं किमर्थम् इति प्रश्ने पयस्सु इत्यत्र स्थानिवद्भावेन विसर्गस्य रुत्वातिदेशेन यत्त्वं प्राप्नोति तद्वारणायैव अश्ग्रहणम् इति वक्तव्यम्। इत ऊर्ध्वं भो भगो अघो इत्यादीनां निपातानां सत्त्वासत्त्व विचारः क्रियते। भोस् भगोस् अघोस् इति त्रयः निपाताः स्वीकर्तव्याः उत न इति विचारः इत ऊर्ध्वं प्रस्तूयते। भवद् भगवत् अघवत् इति एतेषां त्रयाणां शब्दानां संबोधन प्रथमैकवचने भोर् भगोर् अघोर् इति रूपाणि निष्पद्यन्ते। एवं च भोस् भगोस् अघोस् इति सकारान्ताः निपाता त्रयः सन्ति इति स्वीकर्तव्यं वा उत इमानि रूपाणि विभाषा भवद् भगवत् अघवतामोच्चावस्य इति वार्तिकेन सिद्ध्यन्ति अतः एतद्वार्तिक सिद्धा शब्दा एव अत्र अनुकृता इति स्वीकर्तव्यं वा इति प्रश्नः। भोस् भगोस् अघोस् इति सकारान्ताः निपाताश्च सन्ति वार्तिक निष्पन्न संबोधन प्रथमैकवचनान्ताश्च सन्ति उभयोरपि सूत्रे अस्मिन् ग्रहणमस्ति अन्यत्र स्वीकारः अलं नास्ति। अत्र निपातानां स्वीकारे एव भोः हरिहरौ भोः विद्वद्वृन्द भोः गंगे इत्यादीनि रूपाणि सिद्ध्यन्ति वार्तिक स्वीकारे तानि रूपाणि न सिद्ध्येयुः। किमर्थं तदत्र प्रतिपाद्यते। वार्तिकस्य पुल्लिंगे संबोधन एकवचने एव प्रवृत्तिर्भवति। कारणं किं तत्र तस्य वार्तिकस्य अयमर्थः संबुद्ध्येकवचने परे भवद् भगवत् अघवत् एतेषां त्रयाणां शब्दानाम् अव इत्यस्य भागस्य ओकारादेशः तकारस्य रुत्वं भवति इति। तर्हि भवद् इत्यत्र अव इत्यस्य ओकारादेशे भोत् सु इति जाते तकारस्य च रुत्वम् उभयमनेन सूत्रे अनेन वार्तिकेन भवति ओकारादेशः रुत्वं च। तर्हि भोर् सु इति जाते सुलोपोत्तरं भोर् इति रूपम् एवमेव भगोर् अघोर् इति रूपं च सिद्ध्यति। एवं च अस्य वार्तिकस्य पुल्लिंगे एव प्रवृत्तिर्भवति न तु स्त्रियां वा नपुंसके वा। किमर्थं स्त्रीलिंगे तावत् स्त्रीत्व विवक्षायां भवत् शब्दस्य ङीप् प्रसक्तिः वर्तते। अतः ङीप् प्रसक्त्या संबोधनैकवचनस्य ङीपा व्यवधानात् स्त्रियां
भोः इति रूपसिद्धिः भवितुं नार्हति। अतः स्त्रीलिंगे भोर् इति रूपस्य संभावना नास्ति। तत्र भवति हे भवति इत्येव रूपसिद्धिर्भवति। एवं सति भोः गंगे इति प्रयोगः न सिद्ध्येत्। नपुंसके तावत् सोः लुकालुप्तत्वात् सुप्रत्ययपरकत्वाभावाच्च तत्र वार्तिकस्य प्रवृत्तिर्न स्यात्। अतः तत्रापि भोः विद्वद्वृन्द, तत्र भोः इति रूपं भवितुं नार्हति, तेन भोः विद्वद्वृन्द इति प्रयोगः न स्यात्। एवं द्विवचने च भोः इति रूपा सिद्ध्या भोः हरिहरौ इति द्विवचनान्तेन हरिहरौ इति शब्देन सह प्रयोगश्च न स्यात्। एवं च भोः हरिहरौ, भोः विद्वद्वृन्द, भोः गंगे इत्येतेषां प्रयोगानां साधनाय निपातस्य सान्तस्य भोस् भगोस् अगोस् अथवा भोस् इत्यादीनाम् अंगीकारः आवश्यकः। परन्तु अत्र भगोस् अगोस् इति सकारान्त निपातयोः प्रामाणिकत्वे सत्येव स्वीकारः। वस्तुतः तौ अप्रामाणिकौ इति कश्चन विचारः वर्तते। तथा एवं च निपातस्य भोस् इति शब्दस्य स्वीकारः आवश्यकः, अन्यथा एतेषां प्रयोगानां सिद्धिर्न स्यात्। अतः निपातः भोस् इति शब्दः वर्तते इति स्वीकर्तव्यम्। ततः परं वार्तिकस्य का आवश्यकता? विभाषा भवद् भगवदगवतामोच्चावस्य इति वार्तिकस्य आरम्भः आवश्यक एव, तद्वार्तिकम् आरम्भणीयमेव। अन्यथा हे भवन् इतिवत् हे भोः इति अभीष्टः प्रयोगः न स्यात्। निपातं भोः शब्दमादाय अयं प्रयोगः साधयितुं न शक्यते। किमर्थमिति चेत् संबोधनार्थकानां प्याट् पाट् अंग है है भोः इत्यादीनां निपातानां सह प्रयोगः अयुक्तः। अतः एतेषां सह प्रयोगस्य अयुक्तत्वात् हे भोः इति अनयोः शब्दयोः सह प्रयोगः न संभवति। अतः निपात स्वीकारे, यदि वार्तिक निष्पन्नानां स्वीकारे वार्तिक निष्पन्नस्य भोः इति शब्दस्य हे इति शब्देन सह प्रयोगः भवितुम् अर्हति। अतः वार्तिकस्य आवश्यकता वर्तते। किंच भवदादि शब्दयोगे विधीयमानः त्रल् तसिलादयः इतराभ्योऽपि दृश्यते इति सूत्रेण विधीयमानः त्रल् तसिलादयः निपातमात्र स्वीकारेण सिद्ध्येयुः। इतराभ्यः विभक्तिभ्यः भवदादि शब्दयोगे त्रतसौ भवतः इति इतराभ्योऽपि दृश्यते इति सूत्रस्य अर्थः। एवं च भवदादि योगे सर्वनामभ्यः त्रतसोः सिद्धये वार्तिकम् आरम्भणीयमेव, अन्यथा तत्र भोः ततः भोः इत्यादि निरूपाणि न सिद्ध्येयुः। वार्तिकारम्भेनैव तत्र भोः ततः भोः इत्यादीनि रूपाणि सिद्ध्यन्ति। यतः भोः इति शब्दस्य भवत् शब्द प्रकृतिकत्वात् तस्मिन् योगे तत्शब्दात् त्रल् प्रत्ययः तसिल् प्रत्ययश्च सिद्ध्यति। तत्र भोः इति रूपं, ततः भोः इति तत्र भोः इति प्रयोगः, ततः भोः इति प्रयोगश्च सिद्ध्यति। एवं च वार्तिक सिद्धानां भोः भगोः अघोः एतेषां शब्दानाम् आमन्त्रित संज्ञा च सिद्ध्यति। संबोधनैकवचनान्तत्वात् सामन्त्रितमिति सूत्रेण आमन्त्रित संज्ञा च भवति भोः भगोः अघोः इत्येतेषां शब्दानां। तेन आमन्त्रित संज्ञायां सत्यां तत्प्रयुक्तानि कार्याणि च भवन्ति। कानि तानि? आमन्त्रित संज्ञायां सत्यां तिष्ठसि भगोः तिष्ठसि अघोः इत्यत्र निघात स्वरः सिद्ध्यति। अत्र भगोः अघोः इत्यनयोः शब्दयोः इदं फलं भोः इति शब्दस्य नोक्तम्, यतः उभयोरपि भोः शब्दयोः निपातवार्तिक निष्पन्नयोः संबोधनैकवचनान्तत्वेन आमन्त्रित संज्ञाया सत्वात् इदं फलं विशेषतः भोः शब्दस्य इति न, अपितु भगोः अघोः इति शब्दयोरेव। एवं च निपातयोः भगोः अघोः इत्यनयोः शब्दयोः संबोधने शक्तौ निपातयोः भगोः अघोः इत्यनयोः शब्दयोः संबोधने शक्तौ प्रमाणं नास्ति इत्यतः तत्र वार्तिकेन तौ शब्दौ संपाद्य तद्वारा आमन्त्रित निघातः साध्यते। एवमेव आमन्त्रितं पूर्वमविद्यमानवत् इति सूत्रेण वार्तिक निष्पन्नानां आमन्त्रित संज्ञा निष्पन्नानां शब्दानां आमन्त्रित संज्ञायां सत्वा तेषाम् अविद्यमानवद् भावो भवति। तत्फलस्वरूपेण भोः तिष्ठसि भगोः तिष्ठसि अघोः तिष्ठसि इत्यादौ अतिङन्तात् परं तिङन्तं निघन्यते इत्यर्थकेन तिङतिङः इति सूत्रेण तिष्ठति तिष्ठसि इति तिङन्तस्य निघातो वार्यते भोः भगोः अघोः इत्यादीनाम् अविद्यमानवत्वात्।
अतः इदं फलम् आमन्त्रितसंज्ञाया अपरं फलम् एवमेव आमन्त्रितसंज्ञाया अन्यत् फलम् उच्यते। तेषां शब्दानाम् आमन्त्रितसंज्ञाया सद्वात् आम एकान्तरम् आमन्त्रितम् अनन्तिके इति सूत्रेण निघातनिषेधः भवति। आमः परस्य एकान्तरम् आमन्त्रितम् अनुदात्तं न भवति इति तदर्थः। तेन आम देवदत्त भगोः आम देवदत्त अघोः इत्यत्र आमः परस्य एकेन व्यवहितस्य आमन्त्रितस्य भगोः अघोः इत्यनयोः अनुदात्तनिषेधः सिद्धः भवति। एवं एतेषाम् आमन्त्रितसंज्ञाया सत्वात् अस्य च अपरं प्रयोजनं दृश्यते। वाक्यादेः आमन्त्रितस्य असूयासम्मतिकोपकुत्सनभर्सनेषु इति सूत्रं। तेन सूत्रेण वाक्यादौ वर्तमानस्य आमन्त्रितसंज्ञकस्य द्वित्वं विधीयते। तेन भोः आगच्छ इत्यत्र भोः इति आमन्त्रितसंज्ञकस्य द्वित्वे भोः भोः आगच्छ इति प्रयोगः सिद्ध्यति। एवमेव शुभामन्त्रिते पराङ्गवत् स्वरे इति सूत्रेण एतेषां त्रयाणां शब्दानाम् आमन्त्रितसंज्ञाया सत्वात् पराङ्गवद्भावश्च सिद्ध्यति। अतः इमानि प्रयोजनानि साधयितुं वार्तिकम् आश्रयणीयमेव। भोसिति सकारान्तनिपातोऽपि अङ्गीकर्तव्य एव। तेनैव भो हरिहरौ भो विद्वद्वृन्द भो गंगे इत्यादीनि रूपाणि सिद्ध्यन्ति। भगो सगो इत्यनयोर्विषये निपातौ यदि प्रामाणिकौ स्यातां तर्हि तौ स्तां नाम, परन्तु तौ अप्रामाणिकौ इत्यभिप्रायः। एवं च निपातानां सद्भावे अर्थात् भोः इति निपातः कश्चन वर्तते, तथा च वार्तिकनिष्पन्नाः भोः भगोः अगोः इति एते त्रयः शब्दाश्च वर्तन्ते। एवं च निपातानां सद्भावे सूत्रे अस्मिन् तेषामेव ग्रहणं स्यात् प्रतिपदोक्तत्वात् वार्तिकनिष्पन्नानां लाक्षणिकत्वात् तेषां ग्रहणं न स्यात् इति चेत् न लक्षणप्रतिपदोक्तपरिभाषायाः नित्यत्वात् उभयोरप्यत्र ग्रहणं भवत्येव। भुवश्च महाव्याहृतेः इति सूत्रेण महाव्यावृतिग्रहणात् लक्षणप्रतिपदोक्तपरिभाषा नित्या इति ज्ञाप्यते। तत्र भुवः इत्युक्ते प्रतिपदोक्त भुवः शब्दस्यैव ग्रहणे प्रसक्ते महाव्याहृतिग्रहणं व्यर्थं। व्यर्थं सत् किं ज्ञापयति? लक्षणप्रतिपदोक्तपरिभाषा अनित्या इति ज्ञापयति। एवं च प्रभोरिदम् इत्यादौ यत्त्वं स्यात् अतिव्याप्तिः स्यात् इति चेत् न परस्परसाहचर्येण अर्थवतामेव ग्रहणम्। अतः प्रभोरिदम् इत्यत्र अतिव्याप्तिर्नास्ति इति मन्तव्यम्। इत ऊर्ध्वं ससजुषोरुः इति सूत्रमधिकृत्य प्रतिपाद्यते। ससजुषोरुः इति सूत्रं पदस्य इत्यधिक्रियते द्विवचनान्ततया विपरिणमते। ससजुषोः इति तद्विशेषणं। विशेषणत्वात् येन विधिस्तदन्तस्य सूत्रेण तदन्तविधिर्भवति। तेन सान्तस्य पदस्य सजुशब्दान्तस्य पदस्य च रुः स्याद् इत्यर्थः लब्धः। अलोन्त्यपरिभाषया अन्त्यस्य रुत्वं तत्फलितरूपेण आह पदान्तस्य सस्य सजुशब्दस्य रुः स्याद् इति। अत्र रामस् इति स्थिते रामशब्दात् सुप्रत्यये कृते अनुबन्धलोपे रामस् इति जाते अनेन सूत्रेण रुत्वं रुत्वोत्तरम् अनुबन्धलोपे पुनः कर्मसानयोर्विसर्जनीय सूत्रेण विसर्गे रामः इति रूपम्। केवल सजुशब्दस्य रुत्वं व्यपदेशिवद्भावेन भवति। सजुशब्दान्तस्य रुत्वं पदान्तस्य सकारस्य रुत्वं केवल सजुशब्दस्य च रुत्वं व्यपदेशिवद्भावेन भवति इत्याहत्य अस्य सूत्रस्य अर्थः भवति। अत्र विचारद्वयम् उपस्थाप्यते। तदन्तविधिः अत्र कथं भवति इत्येकः विचारः। केवल सजुशब्दस्य रुत्वं भवति व्यपदेशिवद्भावेन इत्युक्तं तस्मिन् विषये व्यपदेशिवद्भावस्य प्रवृत्तिः व्यवस्थापनं च क्रियते। येन विधिस्तदन्तस्य अत्र प्रथमः विचारः। येन विधिस्तदन्तस्य इति सूत्रेण कथमत्र तदन्तविधिः? यतोहि अस्य सूत्रस्य अपवादभूता परिभाषा काचित् वर्तते। ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति। प्रातिपदिकोपादानेन यत् कार्यं विहितं तत्र तदन्तविधिर्नास्ति इति तदर्थः। एवं सति सजुष् शब्दमुपादाय इति प्रातिपदिकमुपादाय रुत्वविधानात् अत्र तदन्तविधे अभावात् सजुशब्दान्तस्य रुत्वं स्यादित्ययमर्थः यः उक्तः सः दुष्करः इत्याक्षेपः। तस्य समाधानमुच्यते। सा परिभाषा प्रत्ययविधौ एव प्रवर्तते। समासप्रत्ययविधौ प्रतिषेधः इत्यस्यैव प्रपञ्चभूता सा परिभाषा। अतः प्रकृतसूत्रे प्रत्ययविधानाभावात् रुत्वविधानात् ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति परिभाषा अत्र न प्रवर्तते। एवं सति तदन्तविधिर्भवति सजुशब्दान्तस्य रुत्वं भवति इत्यर्थः सुकर एव। अत्र प्रमाणं च वर्तते अस्या परिभाषाया प्रत्ययविधौ प्रवृत्तये। सपूर्वाच्च इति सूत्रमेव अत्र प्रमाणम्। अस्मात् सूत्रात् पूर्वत्र पूर्वादिनिः इति सूत्रं वर्तते। सपूर्वाच्च इत्यतः प्राक् सूत्रमस्ति पूर्वादिनिः। पूर्वादिनिः इति सूत्रेण पूर्वशब्दात् इनि प्रत्ययो विधीयते। सपूर्वाच्च इति सूत्रेण यत्किञ्चित् पूर्वकात् पूर्वशब्दाच्च इनि प्रत्ययो विधीयते।
पूर्वादिनिः इत्यत्रैव तदन्तविधिनैव पूर्वान्तात् शब्दाद् इनि प्रत्यये सिद्धे सपूर्वाच्च इति सूत्रं व्यर्थं सत् इमां परिभाषां ज्ञापयति ग्रहणमता प्रातिपदिकेन तदन्तविधिर्नास्ति इति। किंच तस्याश्च प्रत्ययविधौ एव प्रवृत्तिः वक्तुम् उचिता उक्तज्ञापकस्य प्रत्ययविधित्वात्। अतः सजशोरुः इत्यत्र प्रत्ययविध्यभावात् न सा परिभाषा अत्र प्रवर्तते। अतः तदन्तविधिरत्र सुलभ एव। अतः सजुःशब्दान्तस्य ऋत्वम् इत्ययमर्थः साधुरेव। अतः द्वितीय विचारः सजुःशब्दान्तस्य प्रातिपदिकस्य ऋत्वं विधीयते तदन्तविधि न। इदं च ऋत्वं केवल सजुःशब्दस्य च इष्टं परन्तु तस्य ऋत्वं न भवति। व्यपदेशिवद्भावाश्रयनेन सजुःशब्दान्तस्य विहितं ऋत्वं केवल सजुःशब्दस्य च भवति इति चेत् न। व्यपदेशिवद्भावो अप्रातिपदिकेन इति काचित् परिभाषा वर्तते। प्रातिपदिकमुपादाय विहिते कार्ये व्यपदेशिवद्भावो न इति तदर्थः। प्रकृते सजुष్ इति प्रातिपदिकनिर्देशेन ऋत्वस्य विधानात् अत्र व्यपदेशिवद्भावो न प्रवर्तते। अतः केवल सजुःशब्दस्य ऋत्वं न भवति इति चेत् न। सापि परिभाषा प्रत्ययविधावेव प्रवर्तते नायं प्रत्ययविधिः। अतः नात्र व्यपदेशिवद्भाव प्रतिषेधः। अतः व्यपदेशिवद्भावो भवति। अतः केवल सजुःशब्दस्य च ऋत्वं भवत्येव। अतः ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति व्यपदेशिवद्भावो अप्रातिपदिकेन इति परिभाषा द्वयमपि प्रत्ययविधि विषये एव। अतः अत्र उभयमपि प्रवर्तते इति सिद्धान्तः।